गर्दभकुक्कुरकथा। अस्ति वाराणस्यां कर्पूरपट्टको नाम रजकः। स च एकदा सपरिवारो नैशभोजनं समाप्य निर्भरं प्रसुप्तः। तदनन्तरं तद् गृहद्रव्याणि हर्तुं चोरः प्रविष्टः। तस्य प्राङ्गणे गर्दभो बद्धः तिष्ठति, कुक्कुरः च उपविष्टो अस्ति। अथ गर्दभः श्वानम् आह, सखे भवतस्तावदयं व्यापारः। तत् किमिति त्वम् उच्चैः शब्दं कृत्वा स्वामिनं न जागरयसि? कुक्कुरब्रूते, भद्र, मम नियोगस्य चर्चा त्वया न कर्तव्या। त्वमेव किं न जानासि यथा तस्य अहर्निशं गृहरक्षां करोमि? यतु अयं चिरात् निवृत्तो मम उपयोगं न जानाति, तेन अधुना मम आहारदाने अपि मन्दादरः। यतु विना विधुरदर्शनं स्वामिनः उपजीविषु मन्दादरा भवन्ति। गर्दभब्रूते, शृणु रे बर्बर, याचते कार्यकाले यः स किं भृत्यः स किं सुहृत्। कुक्कुरब्रूते, भृत्यान् संभावयेत् यस्तु कार्यकाले स किं प्रभुः। ततो गर्दभः सकोपम् आह, रे दुष्टमते, पापीयंस्त्वं यत् विपत्तौ स्वामिकार्य उपेक्षां करोषि, भवतु तावत्। यथा स्वामी जागरिष्यति तन्मया कर्तव्यं। यतः पृष्ठतः सेवयेत् अर्कं जठरेण हुताशनं, स्वामिनं सर्वभावेन परलोकम् अमायया इति उक्त्वा अतीव चित्कारं कृतवान्। ततः सः रजकस्तेन चित्कारेण प्रबुद्धो निद्राभङ्गकोपात् उत्थाय गर्दभं लघुरेण ताडयामास। तेन असौ पञ्चत्वम् अगमत्। अतः उच्यते, पराधिकारचर्चां यः कुर्यात् स्वामिहित इच्छया स विषीदति चित्कारात् गर्दभस्ताडितो यथा।